सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्दा गोविन्दा दशकम् अम्बत्तिरेण्ड् अन्यावताराणिकरेष्वनिरीक्षितं ते भूमातिरेकमभिवीक्ष्य तदागमोक्षे ब्रह्मा परीक्षितुमना सपरोक्षपावं निन्येतवत्सकना प्रवितत्य मायाम् वत्सा न वीक्ष्य विवसे पशुपोत्करेता नानेतुकाम इव ता रुमतानुवर्ती त्वं सा कवलो भुक्तकवलोकदवांस्तदानीं भुक्तां स्थिरोदित सरोजभवकुमारान् वत्सायितस्तदनुगोपगनायितस्त्वं शिक्यादिपाण्डमुरलीगवलादिरूपः प्राक्वद्विहृद्य विपिनेषु चिराय सायं त्वं माय यात बहुधा व्रज माय यात त्वामेव शिक्य गवलादिमयं तदा नः भूयस्त्वमेव पशुवत्सगबालरूपः गोरूपिणीबिरभिगोपवधूमयीभिः आसादितोऽसि जननी बिरदिभ्रहर्षात् जीवं किञ्चिदपिमानवशास्वगीयं मत्वा तनूच इति रागभरं वहन्त्यः आत्मानमेव तु भवन्तमवाप्यसूनुम् प्रीतिं वनिताशगावः कियतीं प्रदीक्षण गावः एवं प्रदीक्षणविजृम्बितहर्षवारनिःशेषगोपगनलालितभूरिमूर्तिं त्वामक्रजो विभुभुते किल वत्सरान्ते ब्रह्मात्मनोरपि महान् युवयोर्विशेषः वर्षावधौ वत्सपालान् दृष्ट्वा विवेकमशृणे द्रुहिणे विमूढे प्रातितृसप्रतिनवान् मकुटाङ्गदादि भूषांश्चतुर्भुजयुग सजलाम्बुधाभान् प्रत्येगमेव कमला परिलालिताङ्गान् भोगीन्द्रभोगशयदान् नयनाभिरामान् लीलानि व्यासे कृश सनगाधियोगी व्यासेविदान् कमलभोर्भवतो ददर्श निरीक्ष्य सर्वत्र सेवकम् अभिस्वमवेक्ष्य मायानिमग्न मायानिमग्नहृदयो विमुमोह यावत् एको बभूवि तददा न स्यन्मते तदनु विश्वपतिं मुकुस्त्वां न त्वा च दादरिदामयाते बोधै समं प्रमुदितैः प्रविशन्निकेतं वातालयादिबविभो परिपाहि दोगात् सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्दा गोविन्दा